यावते पदगे नमः नमः सहमानाजन व्याधिनीनां पदगे नमो नमः गुभाजनि डंगिने स्तेनानां पदगे नमो नमो निषंगिने जडिदपते तस्कराणां पदगे नमो नमो वंजदे परिवंजदे पदगे नमो नमो निजरवे परिजराजारण्यानां पदगे नमो नमः श्रीगाभिभ्यो दिगागं दद्धो मित्तदां नमो नमो शिवद्धो नक्तंजरभ्य प्रगन्धानां पदगे नमो नमो विघ्नेशिने गिरिजराज गुलुञ्जानां पदगे नमो नमः यशवद्धो खण्डा नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यो नमो नमः आयच्छद्भ्यो विदधद्भश्च नमो नमः स्यद्भ्यो विद्यद्भश्च नमो नमः आसीनेभ्यः शयानेभ्यश्च नमो नमः स्वबद्धो जाग्रद्भश्च नमो नमः स्तिष्ठद्भ्यो धावद्भ्यो नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमः अश्वेभ्यः स्वपतिभ्यश्च नमः नमः व्याधिनेभ्यः विविद्धन्तेभ्यश्च नमो नमः उगन त्रिगम्भदेभ्यश्च नमो नमो गच्छेभ्यो गच्छपतिभ्यश्च व्रातेभ्यो व्रातपतिभ्यश्च नमो नमो गणेभ्यो गणपतिभ्यश्च नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च नमो नमो रथिभ्यो रथेभ्यश्च नमो नमो रथेभ्यो रथपतिभ्यश्च नमो नमः सेनाभ्यश्च नमो नमः क्षत्रुभ्यः सङ्गृहेतुभ्यश्च नमो नमस्तक्षभ्यो रथकारेभ्यश्च नमो नमः कुलालेभ्यः कर्मारेभ्यश्च नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च नमो नमः यदिगर्भो दण्डगर्भश्च नमो नमो मृगगर्भस्वनिभ्यश्च नमो नमः स्वाभ्यः स्वपरिभ्यश्च नमः नमो भवाय रुद्राय नमः सर्वाय मधुपदगे नमो नीलग्रीवाय श्रीकण्ठाय नमः कपर्दिने व्युक्तकेशाय नमः सहस्राक्षाय सदधन्मने नमो गिरिजाय विट्टाय नमो मीडिष्टमाय सुमदे नमो ह्रस्वाय वामनाय नमो बृहते परिधीयसे नमो वृद्धाय संवृद्धने नमो अग्र्याय प्रथमाय नमः आशवे जाधिराय नमः शीघ्राय शीघ्राय नमोर्म्याय चावश्वन्याय नमः स्तोत्रस्याय च दीप्याय च नमो ज्येष्ठाय जगनिष्ठाय नमः पूर्वजाय जावरजाय नमो मध्यमाय जावकल्पाय नमो जगन्याय च बुद्ध्याय नमः सोभ्याय च प्रदर्याय नमो याम्याय क्षेम्याय नमो उर्वर्याय च कल्याय नमः श्रोत्याय च अवसान्याय नमो च कक्षाय नमः श्रवाय च प्रतिश्रवाय नमः आसुतेनाय च असुरथाय नमः चूराय च पविन्दते नमो ब्रह्मणे च वरुचिने नमो पुल्मिने च गवजिने नमः श्रुताय च सुदसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृतवे च प्रभृताय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुद्धमते च नमस्तीक्ष्णेशवे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूत्याय च धरस्याय च नमो नाद्याय च वैशन्ताय च कोप्याय च वट्याय च नमो वश्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईर्याय च अप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपते नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीत्याय च नमः पार्याय च वार्याय च नमः प्रदरणाय चोत्तरणाय च नमः आतार्याय च नमः षष्ट्याय च प्रेण्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगंसिलाय च खजनाय च नमः कपद्दिने च पुलस्ते च नमो गोष्ठ्याय च गिह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च कुरेटाय च नमो हृदयाय च निवेश्याय च नमः पाकं सस्याय च रजस्याय च नमः शुचाय च हरित्याय च नमो लोप्याय च लोप्याय च नमः ऊर्म्याय च शूर्म्याय च नमः प्रण्याय च पर्णसस्याय च नमो मधुरवाणाय च विविक्तते च नमः आच्छिदते च प्रक्षिदते च नमो वक्रिकेभ्यो देवानागम्बदेभ्यो नमः विक्केनकेभ्यो नमो विदन्वत्तेभ्यो नमः निर्गतेभ्यो नमः मीवत्तेभ्यः ग्रापेन्ददत्पदे दरिद्रन्नीरलोहिता येषां पुरुषाणाम् येषां पशूनां माभेर्मारो किञ्चनाममते याते रुद्रशिवाधनो शिवा विश्वाह भेडति शिवा रुद्रस्य भेडति दयानो मृडजीवसेः इमानं रुद्राय तपसेकवर्धिनेः खयद्वीराय प्रभरामहे मतिं यथा न समसद्युपदे जगत्पदे विश्वं विट्टं ग्रामे अस्मिन्नादरं मृडाना रुद्रादरामयस्करिक्षेद्वीराय नमसाविदेवदे यच्चञ्जयोश्चमनुराय जय पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानवुक्षन्तमुदमानवुच्युतं मानोपदीयाक्षितरं मोदमातरं प्रियामाणस्तवो रुद्रवीरिणः
मानस्तोके तनये मानादिमानो गोजमानो स्वेदुरीर्षा वीरान्मानो रुद्रभामिदोपदीरहरिष्मन्तो नमसा विदेमते आराते गोग्न उदपूरिषखे क्षयत्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अधिजदेव प्रोगिराजन शर्म यच्छद्विबर्हाः श्रुतं गत्तसतं युवानं मृगन्न भीमोपहस्तमुग्रम् मृडाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धु श्रेणाः परिणो रुद्रस्य हेतुर्मणक्तु परित्वेषस्य तुर्मतिरडायोः अवस्थिरामगवद्वस्तंष्वमीध्वस्तोकायतनयाय मृडया मेरुष्टमशोदम शिवोनः सुमना भव परमे विच्चाय जन्निदाय कृत्यं वसानाचर्क पिनाकं रे प्रदागिः विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रहं हेतयोऽन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रदा महोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृतिः सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागुं सहस्रयोजने वदन्मानि तन्मसि अस्मिन् महत्तिर्मवेन्तरिक्षे भवादि नीलग्रीवा श्रीकण्ठा सर्वादर्चमाचराः नीलग्रीवा श्रीकण्ठा देवगं रुद्रा पश्रुताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपत्यो विशिखासर्कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पदां पतिरक्षय I love you यदः ये तीर्थानि प्रचरन्ति शिखावन्तो निषङ्गिणः ये एतावन्तश्च भूयागुं स्थितिश्चो रुद्रावितस्थिरे तेषागं सहस्रयोजने वदन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यामेन्तरिक्षे ये द्विजेषामन्नं मातो वर्षमिडवस्तेभ्यो दक्षिणादश प्रतीकेर्दशोदीचेर्दशोध्वाभ्यो नमस्ते प्रयन्तदेजं दिक्ष्मायश्चनोद्वैक्तिदम्बोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं भक्तिवर्धनम् उर्वारुकमिव बन्धनां धृत्योर्मुक्षीयमामृतात् सञ्चमे मयश्च मे प्रियञ्च मे न कामश्च मे दौमनदश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे जदश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सोश्च मे प्रभोश्च मे क्षीरञ्च मे रयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे सुषाद मे सुदिनञ्च मे ओम शांति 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 वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो फलप्रमदनाय नमः सर्वभूतरमणाय नमो मनोन्मनाय नमः ओम नमो भगवते रुद्राय नमस्ते रुद्र हन्मने बाहुभ्याम् यादयजस्य वदमा शिवं बभूवते धनुः शिवाशरव्याजादवदजानो रुद्रमिडया याते रुद्रशिवा तनूरघोरा पापगासिनी मया कृशन्ता विजातसीः यामि शङ्करशन्तः हस्ते विपुरुषस्तवे शिवां गिरित्रतां कुर्माहि पुंसे पुरुषं जगत् शिवेन वश्याद्वा गिरिशाच्चावसं यतो नः सर्वमिज्जगदेक्ष्मजं समनासत् भक्ता प्रथमो दैव्योऽभिषक् अहेतुश्च सर्वाः जपयन् सर्वाशया तथान्यः असौ यस्ताम्रोन्नवतपभ्रस्य मङ्गलः ये च मागं रुद्राभिदो दक्षसदा सह जदो वीतागन्धेन जीमहे असौ योपसर्पति नीलग्रीवो विलोहितः उदैनं गोपादृशन्नदसन्नुदहार्यः उदैनं विश्वाभूतादिशदृष्टोमिडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षादिमीरुषेः अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन् नमः प्रमुञ्चधन्वनस्त्वमभयोराग्नियोज्यान् यास्तते हस्तयुगमपराधा भगवोपप अवदत्यधनस्त्वगन्धहस्राक्यतते शुधे निशीर्यसल्यानां मुखा शिवो निःसुमना भव विद्यन्दनक्कपर्दिनो विशल्यो बाणवाग्मुत अनेसन्नस्येदव आधुरस्य निषङ्गतिः याते हेदर्मे रिट्टमहस्ते बभूवते धनुः तय नमस्ते अस्वादिदाजानात् उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् रणक्तु विश्वतः अथो वेषुधिस्तवारे अस्मन्निधे हितं
नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सर्पिञ्जराय कृषीमते पतये नमो नमो बभ्रसाय विद्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पतये नमो नमो भवस्य हेत्ये जगदां पतये नमो नमो रुद्राजाततापिने क्षेत्राणां नमो नमः सूताय हन्त्यादिवनानां पतये नमो नमो रोहितायस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां ओन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय चन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमः कुकुभाय निषङ्गिनेः स्थैनानां पतये नमो नमो निषङ्गिनजडुमते पतये नमो नमो वञ्जते परिवञ्जते स्तायूनां पतये नमो नमो निचेरवे परिजराजारण्यानां पतये नमस्कृताभ्यो दिगागं तद्भ्योमिद्धदां पतये नमो नमो सिमद्भ्यो नक्तं जरभ्यः पतये नमो नमो उष्णीषिणे गिरिचराय कुलुञ्जानां पतये नमो नमः जुषमद्भ्यो धन्वाभिभ्यः नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विदुजद्भ्यः नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च याने नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः आव्याधिनेभ्यो विविद्धन्तेभ्यः नमो नमो उगनाभ्यश्च वृक्षेभ्यो वृत्तपतिभ्यश्च वो नमो नमो व्रातेभ्यो वातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपे विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निजातेभ्यश्च वो नमो नमः युजगद्भ्यो धन्वगद्भ्यश्च वो नमो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमो नमः स्वाध्यापतिभ्यश्च वो नमः नमो भवाय रुद्राय च नमः शर्वाय च पदपदये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च प्रविष्टाय च नमो मेढुत्तमाय नमो ह्रस्वाय च वामनाय च नमो बृहते च परिशीयते च नमो वृद्धाय च नमो अग्र्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्रियाय च नमः ऊर्म्याय च अवश्वन्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽप्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुजेनाय च आसुरथाय च नमः शूराय च वाभर्मिणे च वरूथिने च नमो भिर्मिणे च भजने च नमः श्रुताय च सुरसेनाय नमो दुन्दुभ्याय च हनन्याय च नमो धृष्टवे च प्रमृदाय च नमो दूत प्रहिताय च नमो निषङ्गेने चेषुधिमते च नमस्तीक्ष्णेषवे च नमः स्वायुधाय च सखन्वने च नमः श्रुत्याय च पच्याय च नमः काट्याय च दीप्याय च स्तूत्याय च सरस्याय च नमो नाद्याय च वैशन्दाय च नमः कूप्याय च वृत्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च दप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आकार्याय च नमः षष्ठाय च फेन्याय
च नमस्य गत्याय च प्रवाच्याय च नम गिरिण्याय च प्रपथ्याय च नमक्यगं शिलाय च क्षजनाय च नमक्कपर्दिने नमो गोष्ठ्याय च गिष्याय च नमस्तल्प्याय च गेष्याय च नमक्काट्याय च गक्वरेष्ठाय च नमो निवेश्याय च नमः पाकं सव्याय च रथस्याय च नमः शिष्याय च हरिस्याय च नमो लोप्याय च नम ऊर्व्याय च सूर्याय च नमः सूर्याय च ब्रह्मसिद्धाय च नमो भगुरमाणाय च विघ्नते नाखितते च प्रखितते च नमो वक्किरिकेभ्यो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमामीभदेभ्यो नमामीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहिता येषां पुरुषाणाम् येषां पशूनां माफेर्मालोपो येषां किञ्चनाममते याते रुद्रशिवादनो शिवा विश्वाहभेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसे इमागं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रबलामहे मतिं यदा नश्चमतस्त्रिपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातनं मृडानो रुद्रोतनो मयस्कदिक्षयद्वीराय नमसा विधेमदे यच्चन्नयोश्च मनुराय जे पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्पकं मान उच्चन्तमुतमानो उच्छितं मानो वदे पितरं मोतमातरं प्रियामानस्तनो रुद्ररीरिषः मानस्तोके धनजे मान आयुषि मानो गोषमानो वीरान्मानो रुद्रभानिदो वधीरहरित्वन्तो नमसा विधेमते आरात्ते गोघ्नमुदपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अधुजदेव प्रोहिराजन शर्म यच्छद्विबर्हाः सुरङ्गर्तसदं युवानं प्रगण्ण भीममुपहत्तमुग्रम् राजरुद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पङ्क्तसेनाः परिणो रुद्रस्य हेतिर्वृणक्तुपरिद्वेषस्य दुर्मतिर्धायोः अवस्थिरामगवच्छत्तनिग्रमीद्वस्तोकाय तनजाय मृडय मीडिष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधं निधाय गत्यम्बदानादिरपिडागं बिभ्रदागि विगिरितविलोहित नमस्ते अस्तु भगवः सहस्राणि सहस्रतो बहोस्तव हेतयः तासामीशानो भगवः पराधीनामुखाकृति सहस्राणि सहस्रतो रुद्रादिभूम्याः तेडागं सहस्रयोजने वधन्वाणि तन्मसि अस्मिन्महत्यन्नवेहं दरक्षे भवाधि नीलग्रीवाशितिकण्ठाः सर्वादः क्रमाचराः नीलग्रीवाशितिकण्ठादिवगं रुद्रा उपसृताः ये वृक्षेण सत्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विधिकादकवर्धिनः ये अन्येन विविध्यन्ति पात्रेण विबुधोजनानि ये पथाम्बधिरक्षजायलभृदाजभृदः ये तीर्थानि प्रजनन्ति जगावन्दोरिडङ्गिणः ये तावन्दस्य भूजावन्दस्य दिशो रुद्राविदस्थिरे तेषां सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दशप्राचेर्दश दक्षिणा दशप्रदेचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते जन्विष्णो यच्चनोद्वेक्तिदम्बो त्र्यम्बकं यजामहे सुगन्धिं वृष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे जमामृताहादे ऊर्च मे सोनृता च मे पदश्च मे रसश्च मे घृतश्च मधुज मे सख्यश्च मे सपेदश्च मे गिडिश्च मे विष्टि जैत्रं च महोत्पिद्यं च मे रयश्च मे राजश्च मे पुष्टं च मे पुष्टि विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च कूयवाश्च मे अन्नं च मे कृश्च मे व्रीहयश्च मे जवाश्च मे माषाश्च मे तिलाश्च मे मुद्गा खल्वाश्च मे गोधूमाश्च मे मसुराः मेणवश्च मे श्यामागाश्च मे नीवाराश्च मे ओम शांति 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 अघोरेभ्यो घोरेभ्यो घोर घोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ओं नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यातयिषश्चिवतमा शिवं भगवते दनहो शिवाशरव्याय तवतयानो रुद्रमृडया याते रुद्रशिवातनोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिजागिषीः यामिषुं गिरिशन्तहस्ते विपश्यस्तवे शिवां गिरित्रतां कुरु मागहिंसे पुरुषं जगते शिवेन वचसा त्वा गिरिशाच्छा वदामसि
यथा न सर्वमिद्यगदयत्मगं सुमनासते अद्यवोचरिवक्ता प्रथमोदेव्योऽभिषेक अहेयुश्च सर्वान् जम्बयं सर्वाश्च यातु धान्यः असौ यस्ताम्रो अर्णवदबभ्रस्सु मङ्गलः ये क्षेमागुं रुद्राभितो दुष्टिश्रुता सहस्रशो वैशाखं हेडगीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन् उत हार्यः उदैनं विश्वा भूतानि सदृष्टो मिडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेदुषे अतो ये हस्य सत्त्वानो तेभ्यो करन् नमः प्रमुञ्चन्धनस्त्वमभयोराग्न्योद्यां या नमो वप अवदत्यधनश्चगन्धहस्राक्षतते शुधे निशीर्यशल्यानां मुखा शिवो नः सुमना भव विद्यं तनक्कपर्दिनो विशल्यो वानवाग्मुता अनेशन्नस्येषवाभ्रस्य निषङ्गतिः या देहे कृष्णमहस्ते बभूव देदनः वित्सदः समयक्मया परिभुजा नमस्ते यत्तायुधाय नाददाय विष्णवे वाप्यामुदते नमो बाहुभ्यां तव तन्वने परिते तन्वनो हेतिरस्मान् वृणक्ति विश्वतः अथो येषु धिस्तवारे अस्मन्निधेहितं नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय पथीनां पतये नमो नमो बभ्रुधादिव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगदां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां पतये नमो नमः सूताय वनानां पतये नमो नमो रोहितायश्च पतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय कृन्दयते पत्तीनां नमो नमः कृत्स्नदीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः कदुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिने यजधिपते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषेरवे परिजराजारण्यानां पतये नमो नमः श्रीकाभिभ्यो दिगागुं दद्भ्यो पतये नमो नमो शिवभ्यो नक्कञ्जरभ्यः प्रगन्धानां पतये नमो नमः उष्णीषिणे कुलुञ्जानां पतये नमो नमः दिशमभ्यो धन्वाविभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विदजद्भ्यो नमो नमस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यो नमो नमः स्वभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यो नमो नमः सभाभ्यश्च सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो स्वपतिभ्यश्च वो नमः नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्च नमो नमः उगणाभ्यस्त्रगम्भदेभ्यश्च वो नमो नमो गुत्सेभ्यो वृत्तपदिभ्यश्च वो नमो नमो देभ्यो रातपदिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च नमो नमो रथेभ्यो रथपदिभ्यश्च वो नमो नमः सेनाभ्यस्तेना नमो नमः क्षत्रुभ्यः सङ्गृहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथगारे नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः युजगेभ्यो दण्डगेभ्यश्च वो नमो नमो मृगयुभ्यश्च वो नमो नमः स्वभ्यः स्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय शितिकण्ठाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय शतधन्वने च नमो गिरिशाय च दुर्विष्टाय च नमो मेरुत्तमाय च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षि नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आगमनाय च नमः शीघ्राय च शीघ्राय च नमः नमः श्रोतस्याय च दीप्याय च नमो